ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। एकवारं मन्त्रम् उच्चार्य अनन्तरं भाष्यम् उच्चारयामः। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत उत्तिष्ठत क्षुरस्य धारा निशिता दुरत्यया क्षुरस्य धारा दुर्गं पथस्तत्कवयो वदन्ति दुर्गं पथस्तत्कवयो वदन्ति। भाष्यं कथम् इति अस्ति मध्ये खलु, ततः आरभ्य भाष्यं पठनीयमस्ति। केन पठ्यते? प्रसाद महोदय पठति। कथं प्राप्य उपगम्य वरान् प्रकृष्टान् आचार्यान् तद्विदः तदुपदिष्टं सर्वान्तरम् आत्मानम् अहमस्मीति निबोधत अवगच्छत न हि उपेक्षितव्यमिति श्रुतिरनुकम्पया आह मातृवत् अतिसूक्ष्मबुद्धिविषयत्वात् ज्ञेयस्य किमिव सूक्ष्मबुद्धिरिति उच्यते। क्षुरस्य धारा अग्रं निश्चिता तीक्ष्णीकृता दुरत्यया दुःखेन अत्ययो यस्याः सा दुरत्यया यथा सा पद्भ्यां दुर्गमनीया तथा दुर्गं दुस्सम्पद्यम् इत्येतत्। पतः पन्थानं तत्त्वज्ञानलक्षणं मार्गं कवयः मेधाविनो वदन्ति। ज्ञेयस्य अतिसूक्ष्मत्वात् तद्विषयस्य ज्ञानमार्गस्य दुस्सम्पाद्यत्वं वदन्ति इत्यभिप्रायः। एवं श्रुतिः स्वयमेव
अयमात्मतत्त्वम् यद्यपि सर्वेषामपि स्वसंवेद्यमस्ति तथापि अनात्मसु तादात्म्यम् इति कारणात् अहं स्वयं तत् इत्युक्ते चैतन्यं सच्चित् घन आनंद स्वरूपः यः अस्ति सः अहमेव तच्चैतन्यम् अहमेव इति तेन स्वात्मतया नावबुध्यते परतया अवबुध्यते इत्युक्ते कुत्रचित् कुत्रचित् उपरि अस्ति विष्णुः वा शिवः वा इति अन्यदृष्ट्या अन्यरूपेण सः पश्यति विचारयति यद्यपि तत्स्वरूपं स्वयमेव यतोहि यः अयं विष्णुः सः एव सर्वजगद्रूपेण अस्ति सर्वसृष्टिरूपेण अस्ति सर्वब्रह्माण्डरूपेण अस्ति परन्तु सः अविचारेण याथात्म्य अनवगमनेन अहं कः इति अवबोद्धुं न पारयति न पारयति इति तत्र दोषः कः इत्युक्ते स्वरूपतया ब्रह्म चैतन्यम् आत्मा तादृशमेव अस्ति कीदृशमस्ति अत्यंत सूक्ष्ममस्ति पुनः अत्यंत सूक्ष्मम् आत्मानम् अवगन्तुम् एषः यः मार्गः अस्ति सः मार्गः तथा नास्ति इत्युक्ते यथा प्रक्रियां पुस्तकेषु पठित्वा भोजन निर्माणं कर्तुं शक्नोति अथवा एकं फॉर्म्यूला किमपि स्थापयति चेत् वस्तु निर्माणं कर्तुं शक्नोति अयं परमात्मा न तथा येन किमपि फॉर्म्यूला दातुं शक्यते यतोहि स्थूल विषयम् अवगन्तुं सरलं भवति परन्तु सूक्ष्म विषयावगमनाय न तथा सारल्यम् अतः अतिसूक्ष्म विषयत्वात् अयं परमात्मा यस्य अवबोधः प्राप्तव्यः सः अयं परमात्मा न तथा स्थूल विषयः इति अतः अतिसूक्ष्म विषयः एतस्मात् अतिसूक्ष्म विषयत्वात् एतस्य मार्गः अपि तथा सरलः नास्ति अतः तदर्थं शुद्ध बुद्धिः आवश्यकी दृष्टान्तं ददाति यथा खड्गः अस्ति खड्गस्य अग्रभागः तीक्ष्णः अस्ति तत्र यदि नृत्यं करणीयं तर्हि सर्वेषां कृते सरलं नास्ति परन्तु यः अभ्यासं करोति सः कर्तुं शक्नोति अतः यद्यपि अयं परमात्मा चक्षुविषयः नास्ति दृष्टिविषयः नास्ति इन्द्रियाणां विषयः नास्ति न तथा अन्यान् विषयान् यथा अवगन्तुं शक्नुमः मनसा वा बुद्ध्या वा न तथा अयं परमात्मा अवगन्तुं शक्यते तथापि अयम् अवगन्तुं शक्यते यथा खड्गे निशिते खड्गे नृत्यं कर्तुं शक्नोति कश्चन तद्वत् एव एतस्मिन् मार्गे यद्यपि अतिसूक्ष्मतया अवबोधनाय अयं मार्गः तथापि अपरं च किमस्ति विविधाः क्रियाः चेत् जनाः सुखेन आनन्देन तत् सर्वं कर्तुं समर्थाः भवन्ति अत्र तु एका एव क्रिया अस्ति सदा सर्वदा आत्म अनात्म विवेकः
अतः एकवारं कृतं चेत् कार्यं सम्पन्नम् इति चिन्तयति। प्रतिक्षणं प्रतिदिनं सदा सर्वदा एतदेकमेव कार्यम्। अतः एकस्मिन् कार्ये बुद्धिः अपि न तिष्ठति, मनः अपि न तिष्ठति। यतोहि एकमेव कार्यं गृहेषु जनाः कृत्वा कार्यालयेषु कृत्वा अपि जामिताः भवन्ति। एतस्मात् अपि जनाः मार्गं त्यक्त्वा गच्छन्ति। जनाः वदन्ति कति वर्षेभ्यः योगं कुर्वन्नस्मि, इतोपि अणिमा सिद्धिः न प्राप्ता, लघिमा सिद्धिः न प्राप्ता। कति वर्षेभ्यः अहम् एतत् कुर्वन्नस्मि, तथापि आत्मावबोधः इति नाभवत्। अथवा आत्मानम् अनात्मानम् अधिकृत्य बोधः अभवत् इति विचिन्त्य प्रतिगच्छति। अतः अयं मार्गः अपि तथा दुष्करः अस्ति, अर्थात् सुदुष्करः अस्ति, न सरलः। किमर्थं श्रुतिः एतदेवं बोधयति? यतोहि मुमुक्षवः भवन्तः आत्मावबोधार्थं प्रयत्नरताः सन्ति। अतः एकैकक्षणम् अत्र अवधातव्यम्, सावधानतया विचारः करणीयः। यदुच्यते तत् सम्यक् मनसि अवधारणीयम्, बुद्धौ अवधारणीयम्। अन्यथा किमस्ति? परमात्मनः वर्णनं शब्दैः कर्तुं न शक्यते, शब्दं विना कर्तुं न शक्यते। शब्दैः कर्तुं न शक्यते, शब्द विना शब्दान् अपि कर्तुं न शक्यते। इत्युक्ते शब्दैः एव वर्णनमपि करणीयमस्ति, शब्दैः कर्तुमपि न शक्यते। इन्द्रियैः अवगन्तुं न शक्यते, द्रष्टुं न शक्यते, इन्द्रियाणाम् उपयोगः करणीयः अस्ति। मनसः विषयः नास्ति, परन्तु मनः एव साधनमस्ति। बुद्धेः विषयः नास्ति, परन्तु बुद्धिः तत्र योक्तव्या अस्ति, बुद्ध्या एव तदवगन्तुं शक्यते। अतः कथं बुद्धेः विषयः नास्ति, कथं बुद्धिद्वारा एव विषयः भवेत् इति उभयमपि तस्य अन्तरं द्रष्टव्यं चेत् सूक्ष्ममन्तरमस्ति। एतदर्थं सावधानतया विवेकपूर्वकं कार्यं करणीयं भवति इति धिया श्रुतिः एतावता एवं सर्वम् उक्तवती। यथा माता बोधयति, पुत्र्याः विवाहः सम्पन्नः, पुत्री यदा श्वशुरगृहं गच्छति तदा माता बोधयति, एतावता भवति मम पुत्री अत्र एवम् आसीत्, इतः परं भवती अन्यत् गृहं गच्छति, अन्ये सदस्याः सन्ति, तेषां सर्वेषां व्यवहारः किञ्चित् भिन्नः भवितुम् अर्हति। अत्र भवती स्व इच्छानुसारं कर्तुं शक्नोति स्म, तत्र तथा न भवेत्। एवं एतेषु विषयेषु अवधानं दातव्यम् इति एकं द्वयं त्रयं चतुष्टयं वदति। तद्वत् श्रुतिः अपि अत्र वदन्ती अस्ति। एवं प्रकारेण हे पुत्रक, हे पुत्राः, एवं कुर्वन्तु, एवमेव आत्मज्ञानं भविष्यति, एषः मार्गः अस्ति इति उक्त्वा इतः परं श्रुतिः परमात्मनः तत्स्वरूपं यस्य स्वरूपस्य निश्चयं कृत्वा, निर्णयं कृत्वा, अहम् इत्युक्ते यदा श्रुतिः वदति तत् त्वम् असि, तदा तत् विषये निर्धारणं करणीयमस्ति। सम्यक् निश्चयं कृत्वा अहं ब्रह्म अस्मि इति बोधः भवति। एवमेव एतदर्थम् अग्रिममन्त्रस्य आरम्भः क्रियते। आदौ भगवान् भाष्यकारद्वारा, भगवता भाष्यकारेण संगतिः प्रदत्ता अस्ति। संगतिं पश्यामः। तत्कथमति सूक्ष्मत्वं ज्ञेयस्य इति उच्यते। स्थूलातावदीयं मेदिनी शब्दस्पर्शरूपरसगन्धोपचिता
सर्वेन्द्रिय विषय भूता सर्वेन्द्रियविषयभूता तथा शरीरम शरीरं तत्र एकैक गुणापकर्षेण एकैकगुणापकर्षेण गन्धादीनां सूक्ष्मत्व महत्व विशुद्धत्व नित्यत्वादि तारतम्यम् गन्धादीनां तारतम्यम् दृष्टम् अबादिषु यावदाकाशमिति ते गन्धादयः सर्वे एव स्थूलत्वादि कारणतः शब्दान्ताः यत्र न सन्ति किमु तस्य सूक्ष्मत्वादि निरतिशयत्वं वक्तव्यम् इति एतत् दर्शयति श्रुतिः। बहु उत्तम संगति अस्ति। तत् कथमति सूक्ष्मत्वं ज्ञेयस्य। ज्ञेयस्य इत्युक्ते परमात्मनः आत्मनः ब्रह्मणः अतिसूक्ष्मत्वं कथम्, अर्थात अतिसूक्ष्मत्वम् इत्युक्ते सूक्ष्म सूक्ष्मतरम अर्थात सूक्ष्मं सूक्ष्मतरम सूक्ष्मतमं सूक्ष्मतममेव अतिसूक्ष्मत्वमिति उच्यते। पृथिव्यादि विषये अस्माभिः पठितं क्रमशः एकैकस्य स्थूलता पुनः एकैकस्य यदा तस्मिन् लयः क्रियते इत्युक्ते कार्यस्य कारणे लयं कुर्वन्तः गच्छामः चेत् तस्य सूक्ष्मता। एवं यथा पृथिव्यादिषु एकस्य अपेक्षया एकं सूक्ष्मम्, एकस्य अपेक्षया द्वितीयम् अधिकं सूक्ष्मं, तदपेक्षया तृतीयम् अधिकं सूक्ष्मं, तदपेक्षया चतुर्थम् अधिकं सूक्ष्मम्, अथवा एकस्य अपेक्षया एकं स्थूलं, यथा आकाशस्य अपेक्षया वायुः स्थूल, वायोः अपेक्षया अग्निः स्थूलः, अग्नेः अपेक्षया जलं स्थूलं, जलस्य अपेक्षया पृथिवी स्थूला। एवं एकैकम् अंशं यदा पश्यामः इत्युक्ते यथा आकाशः शब्दगुणकः आकाशः, न्यायशास्त्रं तर्कशास्त्रम् आकाशे शब्दगुणः वर्तते। इदानीम् इतोपि अधः गच्छामः, आकाशात् वायुः उत्पन्नः, अतः वायोः कति गुणाः भविष्यन्ति? वायोः शब्दगुणः तु भविष्यति, यतोहि आकाशात् अनुवर्तते, पुनः तस्य स्वस्यपि गुणः। वायुः अस्ति, वायोः अग्निः उत्पन्नः, इदानीम् अग्नौ तस्य स्वस्य गुणः, पुनः वायुतः अपि पूर्ववत् परंपरया दो गुणौ प्राप्येते। एवं त्रयः गुणाः इत्युक्ते सत्त्वरजस्तमसिति न, तेषां स्वस्य गुणः। यथा शब्दः आकाशस्य गुणः तद्वत् एवमेव जलमागच्छति, पुनः जले अपि तद्वत् जलस्य स्वस्य गुणः, पुनः अन्येषां त्रयाणां गुणाः। एवं पृथिव्याः
स्वस्य गुणः अन्येषां चतुर्णां गुणः। एवं गुणेषु तारतम्यं पश्यामः, अर्थात एकैकस्य निरन्तरं स्थूलता वर्धते। एतम् अंशमेव स्थूलं सूक्ष्मम् इति अनयोः पूर्वोक्त मंत्र दृष्टान्तम् उदाहृत्य भगवान भाष्यकारः बोधयति। अतिसूक्ष्मत्वं ब्रह्मणः ज्ञेयस्य कथमस्ति इति विचारयामः। विचारे प्रथमं स्थापयति स्थूला तावदियं मेदिनी, इयं मेदिनी, एषा पृथिवी स्थूला अस्ति। एतस्यां पृथिव्याम् एवं चेत कति गुणाः भविष्यन्ति? आकाशस्य गुणः, यतो हि पृथिव्याः उत्पत्तिः कुतः? जलात्। जले आकाशस्य, वायोः, अग्नेः, एते सर्वे गुणाः जलस्य स्वस्य। अतः जलात् यदा पृथ्वी उत्पद्यते तदा पृथिव्यां जलस्यपि गुणः पृथिव्याः अपि। एवं कृत्वा एषा या मेदिनी पृथिवी अस्ति शब्द स्पर्श रूप रस गंधोपचिता, अर्थात एतस्यां पृथिव्यां आकाशस्य शब्द गुणः अस्ति, वायोः स्पर्श गुणः अस्ति, अग्नेः रूप गुणः अस्ति, जलस्य रसगुणः अस्ति, पृथिव्याः स्वस्य गन्धगुणः अस्ति। अतः एतैः पञ्चगुणैः उपचिता, उपचिता इत्युक्ते युक्ता इयं पृथिवी। एवं पश्यामः पुनः सर्वेन्द्रिय विषय भूता च। सर्वेन्द्रिय विषय भूता इत्युक्ते सर्वेषाम् इन्द्रियाणां ग्रहण विषयाः के। श्रोत्रेन्द्रियस्य विषयः कः? शब्दः। स्पर्शेन्द्रियस्य अर्थात् त्वगिन्द्रियस्य विषयः कः? स्पर्शः। तथैव अग्नि, अग्नेः रूपगुणः अस्ति। रूपगुणं गुणं ग्रहीतुं किमिन्द्रियं? चक्षुरिन्द्रियम्। एकैकस्य गुणस्य कृते ग्रहणाय एकैकम् इन्द्रियम्। एकैकम् इन्द्रियम् एकैकं विषयं गृह्णाति। पुनः इन्द्रियमपि कार्यकारणदृष्ट्या, यथा श्रोत्रेन्द्रियम् इति आकाशस्य कार्यम्। आकाश आकाशस्य धर्मान् गुणान् ग्रहीतुं श्रोत्रेन्द्रियम् अर्थात् शब्दं गृह्णाति। श्रोत्रेन्द्रियं शब्दं गृह्णाति। श्रोत्रेन्द्रियं रूपमपि गृह्णाति वा? नैव। रसं गृह्णाति वा? नैव। श्रोत्रेन्द्रियं स्पर्शं गृह्णाति वा? श्रोत्रेन्द्रियं न गृह्णाति, परंतु श्रोत्रेन्द्रियस्य चर्म त्वक्, त्वक् यदस्ति तद् गृह्णाति। अतः यदि कर्णे उष्णतैलं स्थाप्यते चेत उष्णता अनुभूयते। यदा उष्णता अनुभूयते तदा उष्णता अनुभवस्य तत्र कारणं किं भवति? त्वगिन्द्रियं, न तु श्रोत्रेन्द्रियम्। श्रोत्रेन्द्रियं तु केवलं शब्दान् एव ग्रहीतुं शक्नोति। अनन्तरं द्वितीयम् इन्द्रियं किं? त्वगिन्द्रियम्। त्वगिन्द्रियं किं किं ग्रहीतुं शक्नोति? त्वगिन्द्रियस्य मूल ग्रहणं किमस्ति? स्पर्शः। त्वगिन्द्रिये त्वगिन्द्रियस्य स्पर्शग्रहणम् इति अपूर्वता अस्ति।
एवं स्वस्य स्वस्य इन्द्रियस्य स्वस्य स्वस्य एकैक ग्रहणम् इति तस्य तस्य अपूर्वता अस्ति। परन्तु अन्य धर्माः अपि तत्र निहिताः भवन्ति। शब्दः आकाशस्य श्रोत्रेन्द्रियं गृह्णाति, श्रोत्रेन्द्रियस्य अपूर्वता। शब्दं श्रोत्रेन्द्रियमेव ग्रहीतुं शक्नोति, न तु अन्यमिन्द्रियम्। स्पर्शः त्वगिन्द्रियस्य अपूर्वता, स्पर्शं त्वगिन्द्रियमेव ग्रहीतुं शक्नोति। तथैव रूपं चक्षुरिन्द्रियस्य अपूर्वता, चक्षुरिन्द्रियमेव रूपं ग्रहीतुं शक्नोति। एवं सर्वेषाम् इन्द्रियाणां तत्र तत्र अपूर्वता अस्ति। अतः तत्र तत्र एषा या अपूर्वता सर्वेषु इन्द्रियेषु अस्ति, तेषु इन्द्रियेषु एकैक गुणधर्माः ये सन्ति, ते गुणधर्माः तत्र पुनः भविष्यन्ति। उदाहरणं यथा वायुः, तस्य कृते त्वगिन्द्रियं, वायोः स्पर्शः इति विषयः यदा अस्ति, त्वगिन्द्रियं यदा इति विषयः भवति, तदा त्वगिन्द्रियं पुनः वायुः स्पर्शद्वारा किं किं ग्रहीतुं शक्नुयात्। तथैव इत्युक्ते त्वगिन्द्रियं स्पर्शद्वारा किं किं ग्रहीतुं शक्नोति। यदा त्वगिन्द्रिये गुणः स्वस्य अस्ति इत्युक्ते स्पर्शः, तदा स्पर्शद्वारा उष्णताम् अनुभवितुं शक्नोति, शैत्यम् अनुभवितुं शक्नोति। एवमेव एकैकस्य इन्द्रियस्य गुणधर्माः इति अस्माभिः तत्त्वबोधे विशेषवर्णनं श्रुतमासीत्। अतः तद्विषये औदैर्घीकरणस्य आवश्यकता नास्ति। सर्वेन्द्रिय विषयभूता इयं पृथ्वी, एतस्यां पृथिव्यां सर्वेषाम् इन्द्रियाणां विषयाः भवन्ति। इत्युक्ते पृथिव्यां शब्दः अपि अस्ति, पृथिवी शब्दं करोति खलु। पृथिव्यां स्पर्शः अपि अस्ति, स्पर्शद्वारा पृथिव्याः अवबोधः शक्यते। पृथिव्यां रूपमपि अस्ति, हरितम् इत्यादिकं, नदीरूपं पर्वतरूपं रूपमपि अस्ति। पृथिव्यां रसरूपता अपि अस्ति। अतः बहवः मृत्तिकां खादन्ति सुखेन, यतोहि तेषां तत्रापि रसः प्राप्यते। पृथ्वी द्वारा एव सर्वविध अन्नानाम् उत्पत्तिः, अन्येषु विविधाः रसाः। अतः पृथिव्यां रसः अपि अस्ति। पृथिव्यां स्वस्य गन्धः अपि वर्तते। उत्तरोत्तरं यथा उपरि गच्छामः, पृथिव्याः उत्पत्तिः जलात् अस्ति। जले चत्वारः एव एते विषयाः भविष्यन्ति। इत्युक्ते जले शब्दः अस्ति, कलकलध्वनिः श्रूयते। जले स्पर्शः अस्ति, जलस्य शैत्यम् अनुभूयते, उष्णम् अनुभूयते। जले रूपम् अस्ति, जलस्य रूपम् अनुभूयते। गंगाजलं तद् प्रयागराजं गच्छामः चेत् यद्यपि मिश्रितमस्ति जलं, तथापि यमुनायाः जलं कृष्णवर्णीया कृष्णमयं दृश्यते। अनन्तरं गंगायाः जलं श्वेतवर्णीयं दृश्यते। अतः तस्यापि रूपम् अस्ति। रूपम् इत्युक्ते द्रवरूपता अपि अस्ति, वर्णः अपि अस्ति। एवं जले, परन्तु जले गन्धः नास्ति। यदि कुत्रचित् जलं दुर्गन्धायते, तदा तस्य कारणं भवति जले विद्यमानं पृथिव्याः अंशः।
तस्मात् कारणात् तस्मिन् जले दुर्गन्धि। जले स्वयं स्वाभाविकतया गन्धः न वर्तते। एवं उत्तरोत्तरं यथा यथा एकैकस्य कार्यं तस्मिन् कारणे स्थापयामः तदा एकैकस्य गुणस्य तत्र तारतम्यतायां न्यूनम् अथवा अर्थात आधिक्यं वा न्यूनं वा भविष्यति इति तात्पर्यमस्ति। तदेव अत्र सूचयन् अस्ति। सर्वेन्द्रिय विषयभूता च इयं पृथ्वी, अर्थात सर्वेषाम् इन्द्रियाणां विषयाः एतस्यां पृथिव्यां वर्तते तद्भूता इति तात्पर्यमस्ति। इत्युक्ते स्थूला, स्थूलतायाः व्याख्या भवति। स्थूलतायाः व्याख्या तथा च शरीरम्, अनुक्षणमेव भगवान् वदति तथा च शरीरम्, तथा च शरीरम् अर्थात् यथा पृथ्वी तथा शरीरम् अस्माकम्। इत्युक्ते स्थूलमियं इदं शरीरम्। अनन्तरं शब्दस्पर्श रूपरस इत्यादि गन्धाः, तान् गन्धान् ग्रहीतुम् इत्यादिकं सर्वं सामर्थ्यम् अस्ति खलु। नासिका द्वारा गृह्यते, श्रोत्रेण गृह्यते, चक्षुषा गृह्यते, सर्वं ग्रहीतुम् एतस्यां शरीरे सामर्थ्यम् अस्ति। तद्वत् एव इदं शरीरमपि स्थूलम् अस्माकं। यतो हि अत्र ब्रह्म विचारार्थम् उच्यते। अहं स्वम् आत्मानम् अधिकृत्य विचारं कुर्वन्नस्मि, अतः प्रप्रथमं मम पुरतः मम देहः अस्ति, मम शरीरमस्ति। अतः इदं शरीरं स्थूलमिदम्। एतस्मिन् स्थूल शरीरे सूक्ष्म शरीरम्, तस्मिन् सूक्ष्म शरीरे इन्द्रियादीनि एकैकस्य आत्मत्वेन स्थूल शरीरं सूक्ष्म शरीरात् कार्यं करोति। सूक्ष्म शरीरं स्थूल शरीरात् निर्गतं चेत् पुनः श्मशानं प्रति नेतव्यं भवति, श्मशाने यात्रा करणीया भवति, सः मृतः इति उच्यते खलु। अतः स्थूल शरीरस्य कृते सूक्ष्म शरीरं कारणमस्ति। सूक्ष्म शरीरस्य कृते किं कारणमस्ति? अंतःकरणस्य कृते चैतन्यस्य छाया इति उच्यते खलु, पठ्यते अस्माभिः। अतः चैतन्यं कारणमस्ति। उत्तरोत्तरं स्थूलं स्थूल शरीरं, तस्मात् सूक्ष्मं सूक्ष्म शरीरं, ततोपि सूक्ष्मं किम्, अर्थात सर्वथा अत्यंतं सूक्ष्मं किम्, तदात्मा एव। येन सूक्ष्म शरीरमपि शरीरमिव भवति। स्थूल शरीरं सूक्ष्म शरीरस्य संपर्कं प्राप्य शरीरमिव भवति इति दृश्यते। इदानीं पश्यामः। तथा शरीरमिति इत्युक्ते तथा अस्माकं यत्र विवेकः करणीयः अस्ति तत्र एकैक गुणापकर्षेण, एकैकस्मात् एकैक गुणापकर्षणं क्रियते। यथा पृथिव्यां पंचगुणाः सन्ति, एकैक गुणापकर्षणं कुर्मः इत्युक्ते पृथिव्याः उत्पत्तिः जले अस्ति, जले पृथिव्याः लयः क्रियते चेत् गन्धस्य लयः कुत्र भविष्यति? जले भविष्यति। इत्युक्ते गन्धादीनां सूक्ष्मत्व महत्व विशुद्धत्व नित्यत्वादि तारतम्यं अबादिषु यावदाकाशम्, अर्थात पृथिव्याः एकैकस्य गन्धस्य लयः क्रियते इत्युक्ते पृथिव्याः लयः कृता चेत् गन्धः लयः प्राप्तः इति, गन्धस्यपि लयः भवति इति। एकैकस्य लयः यदा क्रियते, पृथ्वीं विहाय कति तत्त्वानि सन्ति? चत्वारि। चतुर्षु तेषां चत्वारः गुणाः। अतः यत्र सूक्ष्मत्वम् आसीत् इत्युक्ते एकैकं क्रमशः यथा अस्माभिः विचारितम्, आकाशः सूक्ष्मः, आकाशात् उत्पन्नः वायुः किंचित् स्थूलः,
वायुवस्ति तस्मात् उत्पन्नः अग्निः इतोपि स्थूलः। अग्नेः उत्पन्नं जलम् इतोपि स्थूलम्। ततः उत्पन्ना पृथ्वी इतोपि स्थूला अतिस्थूला। इदानीं अतिस्थौल्यम् अतिसूक्ष्मं द्वयोः तारतम्यं यदि पश्यामः तर्हि क्रमेण एकैकस्य यदा लयः क्रियते तदा सूक्ष्मं सूक्ष्मतरं सूक्ष्मतमम् इति क्रमेण अस्माभिः अवगन्तुं शक्यते। तदेव अवगमयितुम् अत्र प्रयासः क्रियते। गन्धादयः ये सन्ति ते गन्धादयः इत्युक्ते शब्दस्पर्शरूपरसगन्ध। गन्धादयः कुत्र सन्ति? पंचसु पंचतत्वेषु पृथिव्यादिषु। अतः पृथिव्यादिषु विद्यमानाः ये गन्धादयः सन्ति ते गन्धादयः कुत्र द्रष्टाः? यावदाकाशम् आकाशपर्यन्तं पृथ्वीतः आरभ्य आकाशपर्यन्तं द्रष्टाः। तेषु एकैकस्य गुणापकर्षणं यदा क्रियते अर्थात एकैकं गुणम् अपकर्षयामः इत्युक्ते गन्धम् अपकर्षयामः कुत्र स्थापयामः? जले। ते तथा चेत् कति गुणाः भवन्? चत्वारः। जलस्य गुणम् अपकर्षयामः अग्नौ। एवं चेत् अग्नौ कति गुणाः? त्रयः। एवं क्रमशः एकैकस्य गुणस्य अपकर्षणम् इत्युक्ते लयः लय प्रक्रिया अस्ति। अपकर्षणं यदा क्रियते तदा अन्ततो गत्वा सूक्ष्मः आकाशः तस्य सूक्ष्मगुणः शब्दः इति अवतिष्ठते। आकाशः अपि मायोपहितात् ब्रह्मणः इत्युक्ते ब्रह्म यत् ब्रह्म माया उपहितम् अस्ति यस्य ब्रह्मणः उपाधिः माया अस्ति तस्मात् अर्थात् ब्रह्म अधिकृत्य ब्रह्म अधिष्ठानतया तत्र अस्ति इति तात्पर्यम्। अधिष्ठानतया विद्यमानं ब्रह्म अधिकृत्य माया द्वारा आकाशस्य उत्पत्तिः अस्ति। अतः सूक्ष्मत्वम् इतोपि कुत्र गतं? माया। माया या माया त्रिगुणात्मिका अस्ति यस्याः कार्यं त्रिगुणात्मकम् एतत् ततोपि सूक्ष्मं ब्रह्म अधिष्ठानं परमात्मा इति स्थूलतः सूक्ष्म पर्यन्तं चिन्तनमत्र कारितं भगवता भाष्यकारेण। तत्र एकैक गुणापकर्षेण गन्धादीनां सूक्ष्मत्वं महत्त्वम् अर्थात् तथा किञ्चित् स्थूलं विशुद्धत्वम् इत्युक्ते परमात्म पर्यन्तं विशुद्धान्तःकरण पर्यन्तं पुनः नित्यत्वादि तारतम्यं नित्यादि नित्यम् आकाशः इति नित्यम् उच्यते नित्यत्वादि तारतम्य पर्यन्तं तत्र गम्यते ततः ब्रह्म पर्यन्तं गम्यते इति तात्पर्यमत्र सूचितम्। एते सर्वेपि सर्वे एव स्थूलत्वादि कारणाः शब्दान्ताः। शब्दान्ताः इत्युक्ते गन्धादारभ्य शब्दपर्यन्तम् एते सर्वेपि कारणाः ये सन्ति गन्धादयः ते तेषां लयापकर्षेण किं प्राप्यते? महत्त्वादि तत्र अस्माभिः द्रष्टुम् इति तात्पर्यम्। इदानीम् एते सर्वे गन्धादयः कुत्र? आकाशपर्यन्तं सन्ति। आकाश अनन्तरं मायायां गन्धः नास्ति मायायाः कार्यं गन्धमस्ति इत्युक्ते माया तु मध्ये अस्ति। ततः अयं परमात्मा ब्रह्म चैतन्यं यदधिष्ठान रूपेण अस्ति तस्मिन् एते गन्धादयः न सन्ति। अतः यत्र न सन्ति यत्र इत्युक्ते परमात्मनि न सन्ति तस्य किं रूपं वदामः?
शब्दः अस्ति चेत् आकाशमिति वक्तुं शक्नुमः। स्पर्शः अस्ति चेत् वायोः कार्यं त्वगिन्द्रियमिति वक्तुं शक्नुमः। गन्धः अस्ति चेत् पृथिव्याः कार्यमिति वक्तुं शक्नुमः। इदानीं यस्मिन् एते गन्धादयः न सन्ति तत् किम्? कथं वक्तुं शक्यते? किञ्चित् वा सूक्ष्मं स्थूलं किमपि एकं ग्रहीतुम् अस्ति चेत् किमपि वक्तुं शक्नुमः। स्थूलं सूक्ष्मं तादृशं किमपि ग्रहीतुम् एव नास्ति यत् तद्वत् तथैव इत्युक्ते यस्मिन् न केऽपि गुणाः, अतः परमात्मा निर्गुणः निराकारः इति उच्यते। अतः तस्य किं स्वरूपं वक्तव्यं, किं तस्य सूक्ष्मत्वादि निरतिशयत्वं वक्तव्यं। निरतिशय इत्युक्ते एकम् अस्ति इति, एकस्य अनन्तरं द्वितीयम् अस्ति चेत् अतिशयता। एकस्मिन् अस्ति चेत् एकः एकं किमपि विद्यते, ततः किमपि अधिकं चेत् अतिशयता आगच्छति, ततः किमपि अधिकं चेत् अतिशयता आगच्छति। परमात्मनि नास्ति एकोऽपि गुणः न किमपि, अतः परमात्मा निरतिशय रहितमस्ति। अतः सूक्ष्मत्वादि निरति इत्युक्ते निर्गता अतिशयता इति निरतिशयता, अर्थात आशय रहितं गुणादि रहितं परमात्मा यत् ब्रह्म चैतन्यमस्ति तस्य सूक्ष्मत्व विषये, सूक्ष्मत्वादि निरतिशयत्वादि विषये किमु वक्तव्यम्, कथं वदामः, केन प्रकारेण वदामः? तथापि वक्तव्यं तु अस्ति। अतः तत् किं वदामि इति कृत्वा श्रुतिः प्रारम्भं करोति। इत्युक्ते किं वदामि इति उक्त्वा पुनः वर्णनं तु क्रियते, अन्यथा बोधः नास्ति। यद्यपि परमात्मा ब्रह्मचैतन्यं शब्दादीनां विषयः नास्ति, तथापि कथमपि भवतः पुरतः अहं प्रयत्नं करोमि इति तात्पर्यमस्ति। इति श्रुतिः अत्र निर्देशयति इति मन्त्रं पश्यामः। अशब्दमस्पर्शमरूपमव्ययम् अशब्दमस्पर्शमरूपमव्ययम् तथा रसं नित्यमगन्धवच्च यत् तथा रसं नित्यमगन्धवच्च अनाद्यनन्तं महतः परं ध्रुवम् परं ध्रुवम् निचाय्य तन्मृत्युमुखात् प्रमुच्यते। तन्मृत्युमुखात् प्रमुच्यते अशब्दमस्पर्शमरूपमव्ययम् तथा रसं नित्यमगन्धवच्च यत् ध्रुवम् चाय तन्मृत्युमुखात् प्रमुच्यते अशब्दम अस्पर्शम अरूपम अव्ययम तथा अरसम नित्यम अगंधवच्च यत् अनादि अनंतम महतः परम ध्रुवम निचाय्य तत् मृत्युमुखात् प्रमुच्यते। ये शब्द विच्छेदः। अन्वयः अपि सरलः एव अस्ति। अशब्दम् अस्पर्शम् अरूपम् अव्ययम् तथा अरसम् नित्यम् अगंधवच्च अथवा अगंधवच्च नित्यम् यत् अनादि अनंतम महतः परम ध्रुवम्। तत्
निचाय्य मृत्युमुखात् प्रमुच्यते। अशब्दम अशब्दम ब्रह्म, ब्रह्म इति नपुंसके, अतः नास्ति शब्दः गुणः यस्मिन् तत् अशब्दम। अस्पर्शम नास्ति स्पर्श गुणः यस्मिन् तत् अस्पर्शम। अरूपम नास्ति रूपम यस्य अथवा यस्मिन्, यस्य रूप इति गुणः स्वीकुर्मः चेत् यस्मिन्, रूपं स्वीकुर्मः चेत् यस्य, नास्ति रूपं यस्य तत् अरूपम्। अव्ययम् नास्ति व्ययः यस्य तत् अव्ययम्। अरसम् नास्ति रसः यस्य अथवा यस्मिन् तत् अव्ययम्। नित्यं निरंतरम। अगंधवच्च अर्थात न गंधवत, गंधवत अर्थात गंधः अस्ति अस्मिन् इति गंधवत, नास्ति गंधः अस्मिन् इति अगंधवत। अगंधवत वत् प्रत्यय अस्ति, वत् वत् इत्युक्ते यथा अगंधवत, यथा धनम् अस्ति चेत् धनवत्, तस्मात् भवति धनवान् ज्ञानवान्। तथैव पुल्लिंगे चेत् गंधवान्, अन्यथा नपुंसके ब्रह्म इति गंधवत् अगंधवत्। अनादि नास्ति आदिर्यस्य, न विद्यते आदिर्यस्य तत् अनादिः। अनंतम अनादि नपुंसके अनादि, पुल्लिंगे अनादि। अनंतम नास्ति अंतम यस्य तत् अनंतम। महतः परम, महता महत्वात् अर्थात महत् तत्त्वं यदस्ति तस्मात् अपि परम्। एतत् ध्रुवम् निचाय्य, निचाय्य इत्युक्ते निर्णयं कृत्वा, निश्चयं कृत्वा। किं निचाय्य? तत् तत् परमात्मा यदस्ति तत् ब्रह्म निचाय्य मृत्युमुखात् प्रमुच्यते। यस्य एषः निर्णयः भवति इत्युक्ते, परमात्मनः निर्णयः इत्युक्ते अहं ब्रह्म एव इति निर्णयः इति तात्पर्यम्। एवं साक्षात्कारकृतस्य किं भवति, का स्थितिः? सः मृत्युमुखात् मुक्तः भवति, प्रमुच्यते इति तात्पर्यमस्ति। भाष्यं पश्यामः। अशब्दम् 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 अस्पर्शम् स्पर्शम् अरूपम् अरूपम् अव्ययम् अव्ययम् तथा अरसम् तथा रसम् नित्यम् अगन्धवच्च यत् नित्यम् अगन्धवच्च यत् एतत् व्याख्यातं ब्रह्म अव्ययम् अव्ययम् यद्धि शब्दादिमत् तद्व्येति इदं तु शब्दादिमत्वात् अव्ययं न व्येति। इदं तु न वेदि न क्षीयते। अतः एव च नित्यं यत् हि व्येति तदनित्यम् इदं तु न व्येति। अतः इदं तु न क्षम्यताम्, यत् हि वेति तद् अनित्यम् इदं तु न व्येति अतः नित्यम्।
एकवारम् एतावत् पश्यामः। अशब्दम् अस्पर्शम् अरूपम् अव्ययम् तथा रसं नित्यम् अगन्धवच्च यत् एतत् व्याख्यातं ब्रह्म अव्ययम् इत्युक्ते केन प्रकारेण अर्थः ज्ञातव्यः द्रष्टव्यः इति। अशब्दम् अस्पर्शम् अरूपम् अरसम् अगन्धवच्च नित्यम् नित्यम् अगन्धवच्च नित्यम् अव्ययम् ब्रह्म इति एवं प्रकारेण क्रमः द्रष्टव्यः। एतदर्थमत्र सूचितम्। एतद् व्याख्यातं ब्रह्म अव्ययम्। एतद् व्याख्यातं ब्रह्म कीदृशम्? अव्ययम्। किं व्याख्यातं ब्रह्म? अशब्दम्। अर्थात यस्मिन् एते शब्दादि गुणाः न सन्ति इत्युक्ते अयं परमात्मा अव्ययः। अव्ययः इत्युक्ते परमात्मा पुल्लिंगे अव्ययः, ब्रह्म अव्ययम्। यतो यदा नपुंसके वदामः तदा अव्ययम्। अव्ययम् किमर्थम्? यत् हि शब्दादिमत् अर्थात शब्दादि युक्तः, हिंदी भाषायां शब्दादि वाला, शब्दादि मत, यथा बुद्धिमत अर्थात बुद्धिमान, धीमत धीमान, शब्दादि मत अर्थात शब्दादिमान। यत् ही शब्दादि अर्थात यह शब्दादिमान, यत् ब्रह्म शब्दादि मत, यत् यत् ब्रह्म तु शब्दादि मत नास्ति, अतः यत् ही शब्दादि मत तद्वेति इत्युक्ते तस्मिन् विकारः इति। यदा आकाशः शब्दगुणकः भवति तदा आकाशस्य शब्दरूप अतिशयता इत्युक्ते तस्मिन् आकाशे एकम् अधिकं किमपि आगतम्। यस्मिन् किमपि एकम् अधिकं भवति तस्य वृद्धिरिति उच्यते। एकस्मिन् एकं किमपि न्यूनं तस्य क्षयः इति उच्यते। इत्युक्ते आकाशादयः यथा वृद्धिक्षययुक्ताः सन्ति, परिवर्तनशीलाः सन्ति, परिवर्तनम् एव व्यय शब्देन निर्दिश्यते इति तात्पर्यम्। यत् हि शब्दादिमत् तद्वेति इत्युक्ते शब्दादि गुणाः यत्र यत्र सन्ति तदेव तस्य व्ययः व्यवहारः वृद्धिक्षयः अधिकता आधिक्यं न्यूनम् इति तस्मिन् वर्धते न्यूनं भवति इति जायते। अतः अयं परमात्मा तु इदं तु अशब्दम्। किमर्थम्? अशब्दमत्वात् इत्युक्ते अशब्दादिमत्वात्। शब्दादि अयं तु परमात्मा अशब्दम्। अशब्दम् किमर्थम्? यतो हि शब्दादि मत् अस्ति चेत् शब्दादि युक्तः, शब्दादयः न सन्ति चेत् अशब्दादि युक्तः इत्युक्ते अशब्दादि मत् इत्युक्ते शब्दादि रहितः इति तात्पर्यम्। अयं तु परमात्मा शब्दादि रहितः। शब्दादि रहितः अर्थात शब्दस्पर्शादि सर्व विषयादि रहितः। अतः परमात्मा निर्विषयः इति उच्यते। निर्विषयं ब्रह्म यस्मिन् एकेपि विषयाः ये दृश्यन्ते विषयाः ते विषयाः सर्वेपि एकैकम् इदानीम् एवं विचारं कुर्मः चेत् निर्गताः भवन्ति। अतः निर्विषयं ब्रह्म इति, निर्विषयः परमात्मा इति। शब्दादिमत्वात् अव्ययम् इत्युक्ते न व्येति न च क्षीयते। एतस्मिन् व्ययः नास्ति, क्षयं नास्ति। न व्येति न क्षीयते यदा उच्यते तदा तस्य अपरः अर्थः इति उपलक्षणमस्ति। न वर्धते न च कनीयान् इति अन्य श्रुतयः सन्ति, अन्याः सन्ति, अन्ये मंत्राः सन्ति। ततः अस्माभिः अर्थः ग्रहीतव्यः। न वर्धते न च कनीयान् इत्युक्ते न च एतस्मिन् वृद्धिः अस्ति
न च क्षयः अस्ति इत्यर्थः। न व्येति न च क्षीयते इति। अतः एव एतस्मादेव कारणात् किमुच्यते नित्यम् एतत् नित्यमिति मन्त्रस्य शब्दः अस्ति। नित्यम् एतस्मात् कारणात् एतत् ब्रह्म नित्यम्। नित्यम् इत्युक्ते नितरां सदा सर्वदा तथैव तिष्ठति, नैव न्यूनाधिक्यम् इत्यादिकं तस्मिन् वर्तते इति। अतः नित्यम्। यत् हि व्येति तत् अनित्यम्। यस्य व्ययः भवति इत्युक्ते न्यूनाधिक्यमस्ति तदेव अनित्यमिति उच्यते। इदं तु न व्येति अतः नित्यम्। स्पष्टम्। इतश्च नित्यमनाद्य विद्यमान आदिः इतश्च नित्यम् नित्यमनाद्य विद्यमान आदिः आदिः कारणम् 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 अस्य तदिदम् अनादि अस्य तदमनादि अनादि यत् हि आदिमत् कार्यत्वात् यद्धि आदिमत् कार्यत्वात् अनित्यम् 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 कारणे प्रलीयते यथा पृथिव्यादि कारणे प्रलीयते यथा पृथिव्यादि पृथिव्यादि इदं तु सर्वकारणत्वात् अकार्यम् इदं तु कारणत्वात् अकार्यम् अकार्यत्वात् नित्यम् कार्यत्वात् नित्यम् न तस्य कारणम् अस्ति तस्य कारणमस्ति यस्मिन् प्रलीयते यस्मिन् प्रलीयते इतश्च नित्यम्। अर्थात नित्यम् एतद् ब्रह्म यदुक्तं तस्य एकं कारणं किं दत्तम् एतस्मिन् व्ययः नास्ति, अर्थात क्षय वृद्ध्यादिकं किमपि नास्ति, तस्मात् नित्यमिति उच्यते। इतश्च एतस्मादपि नित्यम् उच्यते इत्युक्ते अपरमपि कारणम् अत्र दर्शयति। किं नित्यम् अनादि अविद्यमानम् अनाद्य विद्यमानम्, अर्थात नित्यम् इत्युक्ते इतश्च नित्यम् एतस्मादपि नित्यम्। किमर्थम् अनादित्वम् अत्र अस्ति। अनादित्वम् अत्र अस्ति इत्युक्ते अविद्यमानम् आदिः। आदिः इत्युक्ते कारणम्। यस्य कारणं भवति इत्युक्ते यस्माद् यदुत्पन्नं तत् कार्यम्। अतः कार्यं यस्मात् उत्पन्नं तत् पूर्वम्, कार्यं परम् इत्युक्ते आदि प्रथमम्। प्रथमं किम् आकाशः प्रथमं, ततः वायुः। अतः प्रथमं तद अनन्तरं, पूर्वं परम् इति विचारयामः चेत् एकः आदिः अर्थात प्रथमः, अपरः अन्तिमः अथवा द्वितीयः तृतीयः चतुर्थः किमपि वक्तुं शक्यते। एकमेव अंशं दर्शयति अविद्यमान आदिः, अर्थात यस्मिन् आदिः नास्ति इत्युक्ते आदिः कथं भवति। आकाशतः वायुः उत्पद्यते इति कारणात् आकाशः वायुतः पूर्वमिति सूच्यते। अतः आदिः इत्युक्ते कारणम्। आकाशस्य कारणत्वं सिद्धं भवति वायोः कारणात्। ब्रह्म परमात्मा यथा आकाशः वायुः इत्यादिकं पश्यामः तर्हि आकाशः कुतः उत्पन्नः, मायोपहितात् ब्रह्मणः आकाशः उत्पन्नः इति पठितम् अस्माभिः। अर्थात आकाशः अपि कार्यम् आकाशस्यपि कारणं यदस्ति तद् आदि।
तस्य प्रथमं किं? मायोपहितः मायोपहितं ब्रह्म आकाशस्य कृते कारणम्। एवमेव वायोः कृते कारणं किमस्ति? आकाशः। अत्र किमस्ति? ब्रह्म कुतः उत्पन्नम्? नास्ति वा? इत्युक्ते ब्रह्म एव मूलतः आदि इति उच्यते। यतो हि ब्रह्म सर्वेषां कारणम् इत्युक्ते सम्पूर्णस्य जगतः कारणं ब्रह्म। अभिन्न निमित्त उपादान कारणं किमस्ति? परमात्मा उच्यते खलु। परमात्मा एव सगुणत्वेन अभिन्न निमित्त उपादान कारणं भवति। निर्गुणत्वेन तदेव ब्रह्म अस्ति। अतः तद् यत् ब्रह्म अस्ति तस्य ब्रह्मणः आदि किमपि नास्ति। इत्युक्ते तत् ब्रह्म कुतश्चित् उत्पन्नम् इति नैव वक्तुं शक्यते, नास्ति एव। सर्वसिद्धान्तानाम् अयम् अभिप्रायः अस्ति। अतः अविद्यमानम् आदिः इत्युक्ते तस्य कारणं नास्ति, तत् स्वयमेव अस्ति। एतस्मात् कारणात् ब्रह्म अनादि, यद्यपि षड् अनादयः भवन्ति। अविद्यापि अनादि अस्ति। कदा आरभ्य अस्ति वक्तुं न शक्यते। जन्म मरणं सर्वं किमस्ति? अनादि अस्ति। कदा आरभ्य जन्म प्राप्यते? किं वदामः? देहः इत्यादिकं। लिंगदेहः, सूक्ष्मदेहः कदा आरभ्य अस्ति? अनादि अस्ति। परन्तु एतेषाम् अन्तम् अस्ति। अनादि अनन्तं यद्यपि षडनादयः सन्ति, परन्तु ब्रह्म विहाय, चैतन्यं विहाय सर्वेपि अनादयः शान्ताः सन्ति। तेषाम् एंडिंग अस्ति, समाप्तिरस्ति। परन्तु ब्रह्म एकमेव अस्ति, यस्य आदिः अपि नास्ति, अन्तमपि नास्ति। अतः अनाद्यनन्तं ब्रह्म इति उच्यते। तदेव अत्र बोधयति। नित्यम् आदि अनादि इत्युक्ते नित्यम् अनाद्य विद्यमानम्। अनादि अस्ति इत्युक्ते अविद्यमानम् आदिः कारणं यस्मिन् नास्ति तदिदम् अनादि। यत् हि आदिमत् इत्युक्ते यस्य कस्यापि आदिः इति उच्यते, आरम्भः इति उच्यते। इत्युक्ते जन्मदिनम् इति प्राप्यते। एतस्य अमुक समये उत्पत्तिः इति वक्तुं शक्यते। यस्य आदिः इति वक्तुं शक्यते। यदादिमत् तत् कार्यं, तत् किं भविष्यति? कार्यं। कार्यमस्ति चेत् कार्यत्वात् अनित्यम्। यत् किमपि कार्यमस्ति तदनित्यम्। अतः तस्य कारणे प्रलीयते। अनित्यम् इत्युक्ते कार्यत्वात् अनित्यम्। अनित्यं यदा कारणे प्रलीयते तदा तत् कार्यं न भवति। पृथिव्याः एतस्मादेव यदा लयः भवति, लय कारणे पृथिव्याः लयः भवति। पृथिव्याः लयः जले भवति। जले यदा पृथिव्याः लयः भवति तदा पृथिवी न विद्यते। अर्थात् यत् तस्य प्रलयः यत् कारणे प्रलीयते। यथा पृथिव्यादि, पृथिव्याः लयः, पृथिवी कार्यमस्ति, पृथिव्याः लयः तस्य कारणे, जले जलं कार्यमस्ति, तस्य लयः अग्नौ, अग्नौ अग्निः जलस्य कृते कारणम्, अग्निः स्वयं कार्यमस्ति, तस्य कारणमस्ति वायुः, अग्नेः लयः वायवी, वायौ, वायौ लयः जातः। अतः एवमेव क्रमेण एकैकस्य लयः, तदेव कार्यकारणमिति उच्यते। अतः कार्यात् कार्यं कारणात्, कार्यस्य लयः कारणे, पृथिव्यादि इति। शिष्टम् अग्रे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम। श्री गुरुभ्यो नमः। हरि ओम। ಧನ್ಯವಾದಗಳು ಸ್ವಾಮಿ. ನಮಸ್ಕಾರಗಳು ಸ್ವಾಮೀಜಿ. ಧನ್ಯವಾದಗಳು. स्वामी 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 ओम धन्यवादः स्वामीजी। ओम धन्यवादः स्वामीजी। नमामि। प्रणमामि स्वामी। ओम ओम ओम। भवतां सर्वेषां बहु विलम्बः भवति। अहं यदा अधिकं समयं स्वीकरोमि, बहूनां रात्रिः खलु। चिंता नास्ति। घंटा कथं गच्छति इति अति उत्तम। समीचीनं। तर्हि अग्रिमपर्याये मिलामः। शुभदिनं स्वामी। अग्रिमकक्षां स्वीकृत्य कुम्भ वेकेशन् स्थापयामि। यतोहि कुम्भसमये तत्र नेट् न भविष्यति। कति लक्षजनाः भवन्ति, यतः पापं इंटरनेट किं कार्यं कुर्यात्। अग्रिमकक्षा अस्ति। अग्रिमकक्षा अनन्तरम् अवकाशं स्थापयामि। अस्तु, मिलामः तर्हि। इत्युक्ते शनिवासरे वा? अग्रिमकक्षा इत्युक्ते भानुवासरे वा? आमामामाम्। भानुवासरस्य कक्षा अस्ति। शुभदिनम्। अस्तु। ओम।